राम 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 सर्वेभ्यः स्वागतम्। इशू स्क्रीन् दृश्यते वा? आम्। गुरुरेव गतिः गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोर्मतिरस्ति गुरौ मम पाहि गुरो श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं लक्ष्मीनाथसमारम्भां नाथयामुनमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभ अविघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा हयग्रीव हयग्रीव हयग्रीवेति यो वदेत् तस्य निस्सरते वाणी जह्नुकन्या प्रवाहवत् असाध्यसाधक स्वामिन् असाध्यं तव किं वद रामदूतदया सिन्धो मत्कार्यं साधय प्रभो विना वेङ्कटेशं ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। Ram Ram Ram. Once again to all of you, Namaste and welcome to all of you who have joined us in the journey of Vishnu Sahasranama Stotram chanting. As always, my sincere salutations to all the Jeshtaha who were in this journey, and all the elderly scholars who are in this journey with us. And thank you all of you for taking time and joining today's class. We made this announcement last week. I'm repeating it for the benefit of the people who have not attended last week. So there is a Vishnu Sahasranama meaning course which has been launched based on Shankaracharya Bhashyam, Sri Shankaracharya Bhashyam. The way it is done is every week the meaning is recorded and uploaded. So there is a new course that is launched. So it is definitely a very good opportunity for us for all of us to kind of learn the meaning of Sahasranama along the side of chanting. Please join that course and you can also learn the meaning of Vishnu Sahasranama. With that, we will go to the chanting of the Dhyana shlokas, and then we will go to the new shlokas. With that, Keshava. Ram Ram Ram. Ram Ram Ram. Please start. Om Shuklambaradharam Vishnum Shashivarnam Chaturbhujam Prasanavadanam Dhyayet Sarva Vignopasantaye Narayanam Namaskritya Naran Chaiva Narottamam Devin Saraswatim Vyasam Tato Jayamudirayet Vyasam Vasishthanaptaram Shaktev Pautramakalmasham Parasharatmajam Vande Sukatatantaponidhim Vyasaya Vishnurupaya Vyasarupaya Vishnave Namo Vai Brahmanidhaye Vasisthaya Namo Namaha Avikaraya Shuddhaya Nityaya Paramatmane Sadaikaruparupaya Vishnave Sarvajishnave Yasya Smaranamatreena Janma Samsara Bandhanat Vimuchyate Namastasmai
विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे। श्रीवैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कङ्कमर्चन्तः प्राप्नुयुर्मानवाः शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुः जन्म संसारबन्धनात्। श्रीभीष्म उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः तमेव चार्चयन्नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन्नमस्यंश्च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखादिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनम् लोकनाथं महद्भूतं Keshava, stop there. सर्वभूतभवोद्भवम्। Will continue there. ओके धन्यवादः प्रतिभा। ब्रह्मण्यम्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनम् लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चेन्नरः सदा परमय्यो महत्तेजः परमय्यो महत्तपः परमय्यो महद्ब्रह्मा परमय्यः परायणम् पवित्राणां पवित्रय्यो मङ्गलानां च मङ्गलम् दैवतं देवतानां च भूतानां यो व्ययः पिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोनुष्टुप् तथा देवः भगवान् देवकीसुतः अमृतांशुद्भवो बीजम् शक्तिर्देवकीनन्दनः त्रिसामा हृदयं तस्य शान्त्यर्थे विनियुज्यते विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् ॐ अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतांशूद्भवो भानुरिति बीजम् देवकीनन्दनः सृष्टेति शक्तिः
उद्भवः क्षोभणो देव इति परमो मन्त्रः शङ्खबृन्नन्दकी चक्रीति कीलकम् शार्ङ्गधन्वा गदाधर इत्यस्त्रम् रथाङ्गपाणिरक्षोभ्य इति नेत्रम् त्रिसामासामगः सामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुः सुदर्शनकाल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम् श्रीमहाविष्णुप्रीत्यर्थे सहस्रनाम पारायणे विनियोगः। धन्यवादः। ऊर्मि। क्षीरोदन्वत्प्रदेशे शुचिमणिविलसत्सैकते मौक्तिकानां मालाक्लिप्तासनस्थस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्दीनः पुनीयादरिनलिनगदा शङ्खपाणिर्मुकुन्दः भूः पादौ यस्य नाभिर्वियदसुरनिलश्चन्द्रसूर्यौ च नेत्रे कर्णावाशा शिरोद्यौर्मुखमपि दहनो यस्य वास्तेयमब्धिः अन्धस्थं यस्य विश्वं सुरनरखगगो भोगी गन्धर्वदैत्यैः चित्रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि। ॐ नमो भगवते वासुदेवाय। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिरिध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं नमः समस्तभूतानां आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्यामम् आयताक्षमलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये। धन्यवादः ऊर्मि। इषु। विश्वं विष्णुर्वषट्कारः भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावः भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदान्नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः
सर्वशिवस्थाणुः भूताधिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभूः शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो हृषीकेशः पद्मनाभोऽमरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्थविष्टस्थविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णः लोहिताक्षः प्रदर्दनः प्रभूतस्त्रितकुब्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणः ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भः माधवो मधुसूदनः Uttamam. Issue continue like that with this shloka. Ishvaro vikrami dhanvi ईश्वरो विक्रमी धन्वी ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः मेधावी विक्रमः क्रमः मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः अनुत्तमो दुराधर्षः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् कृतज्ञः कृतिरात्मवान् कृतज्ञः कृतिरात्मवान् Uttamam. Please note the Mahapranas here. Ishvaro Vikrami Dhanvi Medhavi, then Duradharshaha. There are also Visargas Vikramaha, Vikramaha, Kramaha, Vikramah, Kramaha. Again, Kritagnya, Kritiratmavan. Note these things. Now I will recite full line. ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् Now full shloka. ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् Uttamam. We'll go to the next sloka. Pratibha, you there? You can repeat after I chant. Suresha Sharanam Sharma. सुरेशः शरणं शर्मा Twice, second time. सुरेशः शरणं शर्मा विश्वरेताः प्रजाभवः
विश्वरेताः प्रजाभवः विश्वरेताः प्रजाभवः अहः संवत्सरो व्यालः अहः संवत्सरो व्यालः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः प्रत्ययः सर्वदर्शनः प्रत्ययः सर्वदर्शनः उत्तमम्. Things to note, there is only one Mahaprana which is Prajabhavah. Otherwise Visargas everywhere. Sureshah Sharanam, it becomes Suresha Sharanam. Vishwaretaha Prajabhavah, therefore it is Vishwaretah Prajabhavah. Ahaha Samvatsaro, Ahas Samvatsaro, again Sam and Va Samvatsaro. Ahas Samvatsaro Vyalah. Pratyayah Sarvadarshanaha, Pratyayah Sarvadarshanaha. Please note all these things while chanting. I will chant the full line now. Suresha Sharanam Sharma Vishwaretah Prajabhavah. सुरेशः शरणं शर्मा विश्वरेताः प्रजाभवः सुरेशः शरणं शर्मा विश्वरेताः प्रजाभवः Ahas Samvatsaro Vyalah Pratyayah Sarvadarshanaha. अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः Uttamam. I will chant the full shloka now. Suresha Sharanam Sharma Vishwaretah Prajabhavah. Ahas Samvatsaro Vyalah Pratyayah Sarvadarshanaha. सुरेशः शरणं शर्मा विश्वरेताः प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः सुरेशः शरणं शर्मा विश्वरेताः प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः Uttamam. Next shloka, issue. Ajas Sarveshwara Siddhaha. अजः सर्वेश्वरः सिद्धः अजः सर्वेश्वरः सिद्धः Siddhis Sarvadirachyutah. सिद्धिः सर्वादिरच्युतः सिद्धिः सर्वादिरच्युतः Vrusha Kapirameyaatma. वृषा कपिरमेयात्मा वृषा कपिरमेयात्मा सर्वयोगविनिसृतः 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 Uttamam. Again, just to highlight the Mahapranas, Siddhaha, Siddhihi, there are two Mahapranas there. Again, in Vishnu Sahasranama, we'll get lot of Visargas. That's what the whole Sahasranama will be about. Ajaha Sarveshwaraha, Ajas Sarveshwaraha, Sarveshwaraha Siddhaha, Sarveshwara Siddhaha, Siddhaha Siddhihi. So there we, again anyhow we split there. Ajas Sarveshwara Siddhaha, Siddhihi Sarvadirachyutah, Siddhis Sarvadirachyutah.
So these are the things that to note. Again, nisritah, nihi sritah, nisritah. Note all these things while chanting. Now I will chant the full line. Ajas sarveshwara siddhah siddhis sarvadirachyutah. अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषा कपिरमेयात्मा सर्वयोगविनिसृतः. वृषा कपिरमेयात्मा सर्वयोगविनिसृतः वृषा कपिरमेयात्मा सर्वयोगविनिसृतः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषा कपिरमेयात्मा सर्वयोगविनिसृतः. अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषा कपिरमेयात्मा सर्वयोगविनिसृतः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषा कपिरमेयात्मा सर्वयोगविनिसृतः. उत्तमम्. प्रतिभा. वसुर्वसुमनः सत्यः वसुर्वसुमनः सत्यः वसुर्वसुमनः सत्यः समात्मा सम्मितः समः. समात्मा सम्मितः समः समात्मा सम्मितः समः अमोघः पुण्डरीकाक्षः अमोघः पुण्डरीकाक्षः अमोघः पुण्डरीकाक्षः वृषकर्मा वृषाकृतिः वृषकर्मा वृषाकृतिः वृषकर्मा वृषाकृतिः. Things to note here. वसुर्वसुमनाः सत्यः वसुर्वसुमनाः सत्यः सम्मितः समः सम्मितः समः अमोघः. There Mahaprana is there. अमोघः पुण्डरीकाक्षः. It becomes अमोघः पुण्डरीकाक्षः. वृषकर्मा वृषाकृतिः. श there, make a note there. Now I'll teach the full line. वसुर्वसुमनाः सत्यः समात्मा सम्मितः समः. वसुर्वसुमनः सत्यः समात्मा सम्मितः समः वसुर्वसुमनः सत्यः समात्मा सम्मितः समः अमोघः पुण्डरीकाक्षः वृषकर्मा वृषाकृतिः. अमोघः पुण्डरीकाक्षः वृषकर्मा वृषाकृतिः अमोघः पुण्डरीकाक्षः वृषकर्मा वृषाकृतिः. There, Pratibha, you might want to note the difference between sha and sha. Vrishakarma Vrishakritihi. वृषकर्मा वृषाकृतिः वृषकर्मा वृषाकृतिः. Now I'll repeat the full shloka. Vasur Vasumana Satyah
समात्मा सम्मितः समः अमोघः पुण्डरीकाक्षः वृषकर्मा वृषाकृतिः वसुर्वसुमनः सत्यः समात्मा सम्मितः समः अमोघः पुण्डरीकाक्षः वृषकर्मा वृषाकृतिः वसुर्वसुमनः सत्यः समात्मा सम्मितः समः अमोघः पुण्डरीकाक्षः वृषकर्मा वृषाकृतिः उत्तमम् इषु रुद्रो बहुशिरा बभ्रुः रुद्रो बहुशिरा बभ्रुः रुद्रो बहुशिरा बभ्रुः विश्वयोनिःशुचिश्रवाः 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 अमृतः शाश्वतस्थाणुः अमृतः शाश्वतस्थाणुः अमृतः शाश्वतस्थाणुः वरारोहो महातपाः वरारोहो महातपाः वरारोहो महातपाः उत्तमम् here babhruhu bha is mahaprana there, again sthanuhu tha is mahaprana there, and visargas vishwayonihi shuchishravaha vishwayoni shuchishravaha. Again I have not highlighted here amritaha shashvatah amrita shashvatah sthanuhu. Just note these things. I will chant the full line now. रुद्रो बहुशिरा बभ्रुः विश्वयोनिःशुचिश्रवाः रुद्रो बहुशिरा बभ्रुः विश्वयोनिःशुचिश्रवाः रुद्रो बहुशिरा बभ्रुः विश्वयोनिःशुचिश्रवाः अमृतः शाश्वतस्थाणुः वरारोहो महातपाः अमृतः शाश्वतस्थाणुः वरारोहो महातपाः अमृतः शाश्वतस्थाणुः वरारोहो महातपाः रुद्रो बहुशिरा बभ्रुः विश्वयोनिःशुचिश्रवाः अमृतः शाश्वतस्थाणुः वरारोहो महातपाः रुद्रो बहुशिरा बभ्रुः विश्वयोनिःशुचिश्रवाः अमृतः शाश्वतस्थाणुः वरारोहो महातपाः रुद्रो बहुशिरा बभ्रुः विश्वयोनिःशुचिश्रवाः अमृतः शाश्वतस्थाणुः वरारोहो महातपाः उत्तमम् प्रतिभा सर्वगः सर्वविद्भानुः सर्वगः सर्वविद्भानुः second time सर्वगः सर्वविद्भानुः विश्वक्सेनो जनार्दनः विश्वक्सेनो जनार्दनः विश्वक्सेनो जनार्दनः
वेदविदव्यङ्गः वेदो वेदविदव्यङ्गः वेदो वेदविदव्यङ्गः वेदाङ्गो वेदवित्कविः वेदाङ्गो वेदवित्कविः वेदाङ्गो वेदवित्कविः things to note. Sarvagah sarvavidbhanuh, sarvagas sarvavidbhanuh. Bha vidbhanuh, bha is mahaprana there. Otherwise, it is straightforward. I will chant the full line now. Sarvagas sarvavidbhanuh, Vishwakseno Janardanah. सर्वगः सर्वविद्भानुः विश्वक्सेनो जनार्दनः सर्वगः सर्वविद्भानुः विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गः वेदाङ्गो वेदवित्कविः वेदो वेदविदव्यङ्गः वेदाङ्गो वेदवित्कविः वेदो वेदविदव्यङ्गः वेदाङ्गो वेदवित्कविः सर्वगः सर्वविद्भानुः विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गः वेदाङ्गो वेदवित्कविः सर्वगः सर्वविद्भानुः विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गः वेदाङ्गो वेदवित्कविः सर्वगः सर्वविद्भानुः विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गः वेदाङ्गो वेदवित्कविः उत्तमम् इषु लोकाध्यक्षः सुराध्यक्षः लोकाध्यक्षः सुराध्यक्षः लोकाध्यक्षः सुराध्यक्षः धर्माध्यक्षः कृताकृतः धर्माध्यक्षः कृताकृतः धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुरात्मा चतुर्व्यूहः चतुरात्मा चतुर्व्यूहः चतुर्दंष्ट्रश्चतुर्भुजः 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 उत्तमम् here many mahapranas lokadhyakshah suradhyakshah dharmadhyakshah again two here dharmadhyakshah kritakritah chaturatma chaturvyuha chaturdamshtrash chaturbhujah. So there are totally about 1 2 3 4 5 mahapranas. Have a look at those. Lokadhyakshah suradhyakshah, therefore it becomes lokadhyakshah suradhyakshah dharmadhyakshah kritakritah, again there chaturvyuhah. Here you should note this chaturdamshtrash chaturbhujah. So sha, ta, ra, sha, cha, all the letters should be heard. Chaturdamshtrash chaturbhujah. So you should make a note of all those things. There are 1 2 3 4 5 letters between here. So you should pronounce all the letters there. Chaturdamshtrash chaturbhujah. Please note while chanting. Now I will chant the full line.
लोकाध्यक्षः सुराध्यक्षः धर्माध्यक्षः कृताकृतः लोकाध्यक्षः सुराध्यक्षः धर्माध्यक्षः कृताकृतः लोकाध्यक्षः सुराध्यक्षः धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दंष्ट्रश्चतुर्भुजः चतुरात्मा चतुर्व्यूहः चतुर्दंष्ट्रश्चतुर्भुजः चतुरात्मा चतुर्व्यूहः चतुर्दंष्ट्रश्चतुर्भुजः उत्तमम् लोकाध्यक्षः सुराध्यक्षः धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दंष्ट्रश्चतुर्भुजः लोकाध्यक्षः सुराध्यक्षः धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दंष्ट्रश्चतुर्भुजः लोकाध्यक्षः सुराध्यक्षः धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दंष्ट्रश्चतुर्भुजः उत्तमम् प्रतिभा भ्राजिष्णुर्भोजनं भोक्ता भ्राजिष्णुर्भोजनं भोक्ता भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः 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 अनघो विजयो जेता अनघो विजयो जेता अनघो विजयो जेता विश्वयोनिः पुनर्वसुः विश्वयोनिः पुनर्वसुः विश्वयोनिः पुनर्वसुः उत्तमम् here bhrajishnuh bhra is mahaprana there again bhojanam bhokta sahishnur jagadadijah anagho gha is mahaprana there vijayo jeta vishwayonih punarvasu I have not highlighted I will highlight in the next class vishwayonih punarvasu visarga there just note keep a note of all these things I will teach the full line now भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उत्तमम् full shloka now भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः भ्राजिष्णुर्भोजनं भोक्ता
सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः Ishu. उपेन्द्रो वामनः प्रांशुः उपेन्द्रो वामनः प्रांशुः उपेन्द्रो वामनः प्रांशुः अमोघः शुचिरूर्जितः अमोघः शुचिरूर्जितः अमोघः शुचिरूर्जितः अतीन्द्रः सङ्ग्रहः सर्गः अतीन्द्रः सङ्ग्रहः सर्गः अतीन्द्रः सङ्ग्रहः सर्गः धृतात्मा नियमो यमः धृतात्मा नियमो यमः धृतात्मा नियमो यमः things to note. Upendro Vamanah Pramshuhu Vamanah Pramshuhu Amoghah Gha is Mahaprana there. Shuchirujitah Atindraha Sangraha Atindra Sangraha Sangraha Sargaha Atindra Sangraha Sargaha. We have to note that. Again, Dha is Mahaprana there. Dhritatma Niyamo Yamaha. Now we will chant the full line. उपेन्द्रो वामनः प्रांशुः अमोघः शुचिरूर्जितः उपेन्द्रो वामनः प्रांशुः अमोघः शुचिरूर्जितः उपेन्द्रो वामनः प्रांशुः अमोघः शुचिरूर्जितः अतीन्द्रः सङ्ग्रहः सर्गः धृतात्मा नियमो यमः अतीन्द्रः सङ्ग्रहः सर्गः धृतात्मा नियमो यमः अतीन्द्रः सङ्ग्रहः सर्गः धृतात्मा नियमो यमः उपेन्द्रो वामनः प्रांशुः अमोघः शुचिरूर्जितः अतीन्द्रः सङ्ग्रहः सर्गः धृतात्मा नियमो यमः उपेन्द्रो वामनः प्रांशुः अमोघः शुचिरूर्जितः अतीन्द्रः सङ्ग्रहः सर्गः धृतात्मा नियमो यमः उपेन्द्रो वामनः प्रांशुः अमोघः शुचिरूर्जितः अतीन्द्रः सङ्ग्रहः सर्गः धृतात्मा नियमो यमः. Okay, we will stop the new shlokas there. I will chant from the shlokas that we have learnt today. That's from the 9th shloka. I will chant once. In the interest of time, I will chant all the shlokas once and then we'll go to the practice. Who wants to practice can start raising your hands. Ishvaro vikrami dhanvi medhavi vikramah kramah anuttamo duradharshah कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेताः प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः
वृषा कपिरमेयात्मा सर्वयोगविनिःसृतः वसुर्वसुमनः सत्यः समात्मा सम्मितः समः अमोघः पुण्डरीकाक्षः वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुः विश्वयोनिःशुचिश्रवाः अमृतः शाश्वतस्थाणुः वरारोहो महातपाः सर्वगः सर्वविद्भानुः विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गः वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षः धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दंष्ट्रश्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो चेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुः अमोघः शुचिरूर्जितः अतीन्द्रः सङ्ग्रहः सर्गः धृतात्मा नियमो यमः. Stop there. We'll come back. We will see who are all interested in chanting today. We'll go to the 9th shloka. Here, you can start raising your hands. Anjana Devi, you're Namaste. self-muted. Namaste. Ishvaro Vikrami. ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुद्दमो दुरादर्शः कृतज्ञः कृतिरात्मवान्. Yes, very good. Just two things. I guess you missed the two Mahapranas. Ishvaro Vikrami Dhanvi. Dha is Mahaprana there. Again, Anuttamo Duradharshaha. Dha is Mahaprana there. Both the way places. And also, as far as possible, slowly we will try to overcome our mother tongue influence. Kritagnaha Kritiratmavan. Ta and the we will try to differentiate. Otherwise, it was okay. Thank you. Next is Shivaram Kulkarni. नमो सुरेशः नमः. नमो नमः. नमो नमः. सुरेश शर्मा. श्रूयते न? श्रूयते न? श्रूयते श्रूयते. सुरेश शरणं शर्मा विश्वरेतः प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः. उत्तमम् उत्तमम्. Very good. Thank you. गोपिका. नमस्कारः. नमस्कारः. अजः सर्वेश्वरः. अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषा कपिरमेयात्मा सर्वयोगविनिःसृतः. Very good. Good try. Just one thing there. Sarvadi Rachyutah. Ta there. It is not the Sarvadi Rachyutah. And here Vrisha, it is not Kapira Meyatma. Kapi. Vrisha Kapira Meyatma. Those are the two things. Otherwise, it was good. Thank you. Dhanyavadaha. Shailaja PS. Vasur Vasumanaha. Shailaja, I guess you are self-muted.
Shailaja, I guess you're self-muted. Yes. Vasur Vasumanaha Satyah. वसुर्वसुमना सत्यः समात्मा संवितः समः अमोघः पुण्डरीकाक्षः वृषकर्मा वृषाकृतिः Uttamam. Very good. Very good. Thank you. You can mute yourself. Shruti Harish. हरि ओम Hari Om. Rudro Bahushira. रुद्रो बाहिशिरा बभ्रो विश्वयोनिः शुचिश्रवाः अमृतः शाश्वतस्थाणुः वरारो महाथपाः. Very good. Everything was very nice till the last word. Mahatapaha. There is no Mahaprana there. It is not Mahatapaha. Mahavararoho Mahatapaha. That's all. Okay. Otherwise, it was good. Thank you. Madhumita Sarvagaha. नमस्कारं. Namaskaram. Sarvagaha. सर्वगः सर्वविद्वानुः विश्वक्षेणो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित् कविः. Uttamam. It was good. The only thing is Vedo Veda Vidavyango. That is how many in where they're chanting there they'll say which is correct. Since we are splitting and saying, we will say Vedo Veda Vidavyangaha. That's all. Otherwise, both are correct. There is no there. Dhanyavadaha. Arati Lokadhyakshaha. Louder, louder. I can't hear you. Lokadhyakshaha. Namaste, this is Hari. Do you hear me? Yes, I can hear. Please go ahead. Lokadhyakshaha. धर्मदक्षः कृतः चतुरात्मा चतुर्व्याः चतुर्दंष्ट्रश्चतुर्भुजः. Okay, you can practice once again. That is okay. Lokadhyakshaha, Suradhyakshaha, Dharmadhyakshaha. There, those are the Mahapranas. You can note there. Otherwise, it is okay. Chatdamsha, it was definitely a good try. Next time you can practice once again and then we will come back. Thank you. P. Venkatraman. Same shloka. Lokadhyakshaha. लोकाध्यक्षः धर्माध्यक्षकृतः चतुरात्मा चतुर्व्यूहः चतुर्दंष्ट्रश्चतुर्भुजः. Uttamam. Very good. Very good. Priya Muralidharan. Priya Muralidharan. Namaskaram. Namaskaram. Brajishnu. Brajishnorbhojanam bhokta savishnu jagadadijaha anagho vijayo jeta vishvayonir punarvasuhu. Uttamam. Which was good. Sahishnur Jagadadijaha. There, anyhow, you corrected later, which was correct. Brajishnur Bhojanam Bhokta, which is correct. Thank you. Dhanyavadaha. Thank you. Achyut. Achyut Kuikel. I guess I'm not sure if I'm pronouncing it correct. Achyut. Achyut, you are self-muted. Namaskaram. Namaskaram. Upendro Vamanaha. Achyut, you are on. I couldn't hear you. Can you tell the sloka again? I guess you went on mute. Upendro Vamanaha. Upendro Vamanaha Pramsuhu Amogaha Suchirurchitaha Atindraha Sangraha Saragaha. Dhritatma. Niyamo Yamaha. Okay, very good. Thank you. Looks like some network issue. Otherwise, it was very good. Well split and said the shloka. Very good. Thank you. Dhanyavadaha. Subramanian, yes. Namaskaram.
Namaskaram. Vedyo Vaidya. वेद्यो वैद्य सदा यो हि I guess I have not got. Okay, no problem. Continue. Yes. वेद्यो वैद्य सदा यो हि वीरः माधवो मधुः अतीन्द्रियो महामायः महोत्साहो महाबलः. Tamam, very good. Next week you should start teaching yoga. Very good. It was really nice. Thank you. We'll Thank you. go back to the 8th shloka, 9th shloka again. Sudha ke Ishvaro Vikrami. Sudha ke. You're self-muted, I guess. Ram Ram Ram. Ram Ram Ram. Ishvaro Vikrami. ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान्. Tamam. I'm just having a look at the time. Oh, we are at 8:30. Maybe just one more. Please mute yourself. Others, please mute yourself. Mahesh Kumar. Mahesh Kumar. Next, Ajaha Sarveshwarah. अजः सर्वेश्वरः सिद्धिः सिद्धिः सर्वादिरच्युतः वृषा कपिरमेयात्मा सर्वयोगविनिसृतः. There, Ajaha Sarveshwarah Siddhah. Siddhah. Then second time it is Siddhihi. That's one. And then Vinisritaha. You have to say the third letter full. Sarvayoga Vinisritaha. That is full. Okay. Dhanyavadaha. Arti Parthasarathi. Vasur Vasumanaha. Ram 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 Ram. Ram Ram Ram. Vasur Vasumanaha. वसुर्वसुमनः सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षः वृषकर्मा वृषाकृतिः. Very good. I could hear two voice, which is very good. Definitely. Thank you. Dhanyavadaha. Anuradha Anisetti. Anuradha. Namaste. Rudro Bahushira. रुद्रो बहुशिरा बभ्रुः विश्वयोनिः शुचिश्रवाः अमृतः शाश्वतस्थाणुः वरारोहो महातपाः. Uttamam. Here Vishwayonihi Shuchishravah. It is not Shushi. I heard it as Shushi. I'm not sure if you said that way. Vishwayonihi Shuchishravah. Otherwise it was correct. Shuchishravah. Correct. Okay. Thank you. Dhanyavadaha. Priyadarshini Palani Sarvagaha. Namaskaram Mahodaya. Namaskaram. सर्वगः सर्वविद्भानुः विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गः वेदाङ्गो वेदवित्तविः. Uttamam. Very Uttamam. Rajalakshmi. Namaste. Lokadhyakshah. लोकाध्यक्षः सुराध्यक्षः धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्द्रंष्टः चतुर्भुजः. उत्तमं. धन्यवादः. वै महालक्ष्मी. सेल्फ म्यूटेड. भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो देता
विश्वयोनिः पुनर्वसुः. Okay, धन्यवादः. Maybe one more. संकृति उपेन्द्रो वामनः. उपेन्द्रो नमस्कारं. नमस्कारम्. उपेन्द्रो वामन प्रांशुः अमोघः सुचिरूर्जितः अतीन्द्रः सङ्ग्रहः सर्गः धृतात्मा नियमो यमः. धन्यवादः. So totally today we were able to cover 9 shlokas. In the last class we covered 8 shlokas. Today we covered 9. The goal is that we should every week we should be able to cover at least 10 shlokas. Maybe from next week what we will also do is we will not be saying the dhyana shlokas full. Maybe we will say only the few selected shlokas and the dhyanam, and then we will start from the Sahasranama shlokas so that we get more time for learning new shlokas and also for practicing that way. As always, the situation is becoming better in the world because of everyone's prayer. Please continue praying for everyone. Please chant Vishnu Sahasranama every day. If you're not able to chant, please listen to Vishnu Sahasranama every day. That itself will provide the solution for the Kantaka that has come to the entire world. Loka samastaha sukhino bhavantu sarvesham ram ram ram. Dhanyavadah. We'll meet in the next class. Namaste. धन्यवादः. नमस्ते.